पायस्वती प्रादिशः सन्तो मह्यम् ओम विष्णुराराटमशे विष्णोस्त्रप्तेषो विष्णुस्यूरस् ओम दधिक्राणो अकारिकं विष्णोरस्वस्य वाजिनः सुरभीनो मक्षे घृतामस्य यो निर्भृतायते माधुक्षरन्ते सन्धावः माध्वेर्णः सन्वंशदे मधुरहितमपागुणससयो ससवो ग्रहणमुदमः सारस्वती तु पञ्चदा सुदेशे भवसरितः पञ्चाप्रतिष्ठानां समर्पयामि पञ्चस्यारिष्टये यजमाम्बरो गन्धसे सोममवतु उत अनेशन्नस्य जाइका बाहुभ्यां तदेन मायाते रुद्रशिवा तरोरघोरा पापकाशिनी तया न सन्वा शन्तमया गिरिशन्तावे सर्पात्तक्षकः प्रमुखः सतः मेव सुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं